श्रीऋषिस्तुतिः। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त। भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त। भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त। भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त। भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः। सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्। भृगुर्वसिष्ठः क्रतुराङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः। रैम्भ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरपिङ्गलो च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाच्च तद्वत्। दुःखः प्रणाशस्विः सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात्।